श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे सप्तसप्ततितमः सर्गः। निकुम्भो भ्रातरं दृष्ट्वा सुग्रीवेण निपातितं प्रदहन्निव कोपेन वानरेन्द्रम् अवैक्षता। ततः स्रग्दामसन्नद्धं दत्तपञ्चाङ्गुलं शुभम् आददे परिघं वीरः नगेन्द्रशिखरोपमम्। हेमपट्टपरिक्षिप्तं वज्रविद्रुमभूषितं यमदण्डोपमं भीमं रक्षसां भयनाशनम्। तमाविध्य महातेजाः शक्रध्वजसमं तदा विननादविवृत्तास्यः निकुम्भो भीमविक्रमः। उरोगतेन निष्केण भुजस्थैरङ्गदैरपि कुण्डलाभ्यां च चित्राभ्यां मालया च विचित्रया। निकुम्भो भूषणैर्भाति तेन स्म परिघेण च यथेन्द्रधनुषा मेघः सविद्युत् स्तनयित्नुमान्। परिघाग्रेण पुस्फोट वातग्रन्थिर्महात्मनः प्रजज्वालसघोषश्च विधूम इव पावकः। नगर्या विटपावत्या गन्धर्वभवनोत्तमैः सह चैवामरावत्या सर्वैश्च भवनैः सह। सतारग्रहनक्षत्रं सचन्द्रं समहाग्रहं निकुम्भपरिघाघूर्णं भ्रमतीव नभस्थलम्। दुरासदश्च सञ्जग्ने परिघाभरणप्रभः कपीनां स निकुम्भाग्निः युगान्ताग्निरिवोत्थितः। राक्षसा वानराश्चापि न सेकुः स्पन्दितुं भयात् हनूमांस्तु विवृत्योरः तस्थौ प्रमुखतो बली। परिघोपमबाहुस्तु परिघं भास्करप्रभं बली बलवतस्तस्य पातयामास वक्षसि। स्थिरे तस्योरसि व्यूढे परिघः शतधा कृतः विशीर्यमाणः सहसा उल्काशतमिवाम्बरे। स तु तेन प्रहारेण विचचालमहाकपिः परिघेण समाधूतः यथा भूमिचलेचलः। स तदाभिहतस्तेन हनूमान् प्लवगोत्तमः मुष्टिं संवर्तयामास बलेनातिमहाबलः। तमुद्यम्य महातेजाः निकुम्भोरसि वीर्यवान् अभिषिक्षेप वेगेन वेगवान् वायुविक्रमः। ततः पुस्फोटचर्मास्य प्रसुस्राव च शोणितम् मुष्टिना तेन सञ्जग्ने ज्वाला विद्युदिवोत्थिता। स तु तेन प्रहारेण निकुम्भो विचचालः स्वस्थश्चापि निजग्राह हनूमन्तं महाबलम्। विचुक्रुशुस्तदा सङ्ख्ये
भीमं लङ्कानिवासिनः निकुम्भेनोद्यतं दृष्ट्वा हनूमन्तं महाबलम् स तदा ह्रियमाणोऽपि कुम्भकर्णात्मजेन आजघानानिलसुतः वज्रकल्पेन मुष्टिना आत्मानं मोचयित्वाथ क्षितावभ्यवपद्यत हनूमान् उन्ममाथाशु निकुम्भं मारुतात्मजः निक्षिप्य परमायत्तः निकुम्भं निष्पिपेशः उत्पत्य चास्य वेगेन पपातोरसि वीर्यवान् परिगृह्य च बाहुभ्यां परिवृत्य शिरोधराम् उत्पाटयामास शिरः भैरवं नदतो महत् अथ विनदति सादिते निकुम्भे पवनसुतेन रणे बभूव युद्धम् दशरथसुतराक्षसेन्द्रसून्वोः भृशतरमागतरोषयोः सुभीमम् व्यपेते तु जीवे निकुम्भस्य हृष्टाः विनेदुः प्लवङ्गाः दिशः सस्वनुश्च चचालेव चोर्वीपफालेव च द्यौः भयं राक्षसानां बलं चाविवेश इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 77तमः सर्गः।